स्वशिशुभ्यः वयं शिक्षां दापयामः यत् ते सुसंस्काराणाम् अर्जनं कुर्वन्तु। सुसंस्काराणाम् आशयं जनाः इत्थं मन्यन्ते यत् ते स्वजीविका भोजनावासविकाससम्बद्धसमस्यानां समाधानम् ईहन्ते। ईश्वरं प्रति न भवति कस्यापि ध्यानम्। केषाञ्चिन् नराणां सन्निधौ एतावद् वैभवं वर्तते यत् तेषां कृते परमात्मनः स्मरणाय न प्रतीयते काचिदावश्यकता। किन्तु एतत् सर्वं पार्थिवमेवास्ति। अनिच्छन् अपि सर्वं वैभवम् इहैव विहाय गमनं भवति अनिवार्यम्। अस्यां स्थितौ ईश्वरस्य परिचयैव एकमात्रः सबलः आधारः, यस्य वितरणं करोति यथार्थगीतायाः एषा सीडी नाम सान्द्रमुद्रिका, तस्याः प्रसारणञ्च। श्री परमात्मने नमः। यथार्थगीता श्रीमद्भगवद्गीता अथ 10मोऽध्यायः। गताध्याये योगेश्वरः श्रीकृष्णः परमगुप्तराजविद्यायाः चित्रणं कृतवान्, या निश्चयरूपेण कल्याणकारिणी अस्ति। 10मे अध्याये श्रीकृष्णस्यास्ति कथनं यन्महाबाहो अर्जुन मम परमरहस्ययुतं वचनं पुनः आकर्णय। अत्र पूर्वोक्तोपदेशसन्दर्भस्य द्विरावृत्तेः किमस्ति प्रयोजनम्? वस्तुतः साधकस्य कृते सिद्धौ परिपक्वता प्राप्तिं यावत् विघ्नबाहुल्यस्य क्रमश्चलति। यथा यथा साधकः स्वरूपे स्वयं घटयति सन्निवेशयति वा, तदा प्रकृतेः आवरणानि सूक्ष्मतां यान्ति, नवानि नूतनानि दृश्यानि दृश्यन्ते। तस्य अवबोधं महापुरुषाः एव कारयन्ति, स न जानाति। यदि महापुरुषाः मार्गदर्शनक्रियां त्यजेयुः, तदा साधकः स्वरूपोपलब्धेः परिवञ्चितो भविष्यति। यावत् स स्वरूपतः दूरमस्ति तावत् सुस्पष्टमस्ति यत् प्रकृतेः न किमपि आवरणं वर्तते एव। पथच्युततायाः तथा गतिभङ्गतायाः सम्भावना वर्तते। अर्जुनः शरणागतः शिष्यः अस्ति। तेनोक्तं शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम्। भगवन्, अहं ते शिष्योऽस्मि, शरणागतोऽस्मि, मां सम्भालय। अतो हि तस्य हितकामनया योगेश्वरः पुनः समुदीरयति। श्रीभगवानुवाच। भूय एव महाबाहो शृणु मे परमं वचः, यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। महाबाहो अर्जुन, मम परमप्रभावयुक्तं वचनं पुनः सन्धारय। यद्वचनं तवोपरि प्रकृष्टप्रेमभावनया तव हितेच्छया कथयिष्यामि। न मे विदुः सुरगणाः
प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः। अर्जुन, ममोत्पत्तिं देवतापि न जानन्ति न च महर्षिगणाः बुध्यन्ते। श्रीकृष्णेनोक्तमासीत् जन्म कर्म च मे दिव्यं नाम मदीयं तज्जन्म कर्म च अलौकिकमस्ति। एभिः चर्मचक्षुभिः न द्रष्टुं शक्यते मामकं जन्म कर्म च। अतएव तन्मम प्राकट्यं देवाः महर्षिस्तरं प्राप्ताः जनाः अपि न जानन्ति। अहं सर्वप्रकारेण देवानां महर्षिणां चास्तित्वस्य आदिकारणमस्मि। यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते। यो जनः मां जन्म मृत्युरहितम् आद्यन्तरहितं सर्वलोकस्य महान्तमीश्वरं साक्षात्कारं सहितं वेत्ति स पुरुषः मरणधर्मेषु मनुष्येषु ज्ञानवान् अस्ति। अर्थात् अजम् अनादिं सर्वलोकमहेश्वरञ्च सम्यग् रूपेण अवबोधनम् एव ज्ञानम् अस्ति। अपरञ्च अयं ज्ञानयुक्तः पुरुषः सर्वपापेभ्यः मुच्यते, न तस्य भवति पुनर्जन्म। श्रीकृष्णः कथयति यत् इयमपि उपलब्धिः ममानुदानम् अस्ति। बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं चाभयमेव च। अर्जुन, निश्चयात्मिका बुद्धिः साक्षात्कारसहितं ज्ञानं लक्ष्ये विवेकपुरस्सरा प्रवृत्तिः क्षमा शाश्वतसत्यम् इन्द्रियाणां दमनं मनसः शमनम् अन्तःकरणस्य प्रसन्नता चिन्तनपथस्य कष्टं परमात्मजागृतिः स्वरूपप्राप्तिकाले सर्वस्वस्य विलयः इष्टं प्रति अनुशासनात्मकं भयं प्रकृतितः निर्भयत्वं तथा अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः। अहिंसा अर्थात् निजात्मनः अधोगतितः निवारणाचरणं, समता अर्थात् यत्र विषमता न स्यात्, संतोषः तपः अर्थात् मनसा सहितानीन्द्रियाणि लक्ष्यानुरूपं तापनं, दानम् अर्थात् सर्वस्वस्य समर्पणं भगवत्पथे, मानापमानयोः सहनम्। अनेन प्रकारेण प्राणिनामुपर्युक्तभावाः मत्तः प्राप्ताः भवन्ति। इमे सर्वे भावाः दैवीचिन्तनपद्धतेः लक्षणानि सन्ति। एतेषां भावानाम् अभावाः एव आसुरीसम्पदः सन्ति। महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता
येषां लोक इमाः प्रजाः। सप्तर्षिः अर्थात योगस्य सप्तक्रमिकाः भूमिकाः अर्थात शुभेच्छा, सुविचारणा, तनुमनसा सत्वापत्तिः, असंसक्तिः, पदार्थाभावना, तुर्यगा च तथा एतैः सप्तभिः अनुरूपम् अंतःकरणचतुष्टयं नाम मनः, बुद्धिः, चित्तम्, अहङ्कारश्च तस्यानुरूपं मनः यन्मयि भावयुक्तमस्ति एतत् सर्वं ममैव संकल्पात् अर्थात मम प्राप्तेः संकल्पात् तथा यहाँ मम प्रेरणया भवति। सप्तभूमिकाः तथा अंतःकरणचतुष्टयं परस्परं पूरकौ स्तः। एतत् सर्वं मम द्वारोत्पद्यन्ते। अस्मिन् संसारे इमाः सम्पूर्ण दैवी सम्पदः एतत् प्रजाः सन्ति। यतो हि सप्तभूमिकानां संचारे दैवी सम्पदः एव सन्ति न अन्याः। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः। यहाँ पुरुषः योगस्य तथा मम उपर्युक्त विभूतीनां साक्षात्कारेण मां जानाति स स्थिर ध्यान योग द्वारा मयि सदैकी भावेन स्थितः भवति। अत्र किंचिदपि संशयः नास्ति। येन प्रकारेण वायुरहितस्थाने स्थापितस्य दीपकस्य शिखा रुज्वी चकास्ति न भवति कंपनम्, योगिनां जितचित्तस्य इयमेव परिभाषा अस्ति। प्रस्तुत श्लोके अविकम्पेन इति शब्दः अस्य आशयोपरि संकेतयति। अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः। अहं निखिल जगदुत्पत्ति कारणमस्मि। मत्प्रभावतः एव अखिलं जगच्चेष्टते। इत्थं ज्ञात्वा श्रद्धाभक्तियुतः विवेकवान् पुरुषः निरन्तरं मां भजति। तात्पर्यमिदमस्ति यत् योगिभिः द्वारा ममानुरूपं याः प्रवृत्तयः जायन्ते तासां प्रवृत्तीनाम् उत्पादनम् अहमेव करोमि। स ममैव प्रसादः अस्ति। कथमस्ति? एतत् पृष्ठाध्याये स्थाने स्थाने चित्रितं कृतम्। ते निरन्तरं भजनं कथं कुर्वन्ति? अत उपरि श्रीकृष्णः कथयति। मच्चित्ता मद्गत प्राणा बोधयन्तः परस्परम् कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। अन्यस्मै कस्मैचित् स्थानं न दत्वा मयि चैव निरन्तरं चित्तं योजकाः, मयि चैव प्राणान् प्रयोजकाः सदैव परस्परं मम प्रक्रियाणां बोधं कुर्वन्ति। मम गुणगानं कुर्वन्तः एव सन्तुष्टाः जायन्ते तथा निरन्तरं मयि चैव रमन्ते।
तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् ददामि बुद्धियोगं तं येन मामुपयान्ति ते। निरन्तरं मम ध्याने संलग्नानां तथा प्रेमपूर्वक भजतां तेषां भक्तानां कृते अहमेव तद्बुद्धियोगम् अर्थात् योगे प्रवेशदां बुद्धिं ददामि यया ते मां प्राप्ताः भवन्ति अर्थात् योगस्य जागृतिः ईश्वरस्य अनुदानम् अस्ति। स अव्यक्तः पुरुषः महापुरुष योगे प्रवेशदापयित्रीं बुद्धिं कथं ददाति? तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। तेषां भक्तानाम् उपरि पूर्णानुग्रहं कर्तुम् अहं तेषाम् आत्मनः अभिन्नो भूत्वा सारथी सम्भूय अज्ञानादुत्पन्नं गाढान्धकारं ज्ञानरूपदीपकद्वारेण प्रकाशितं कृत्वा नाशयामि। वस्तुतः केनापि स्थितप्रज्ञेन योगिना यावत् स परमात्मा तस्य आत्मना जागृतो भूत्वा प्रतिपलं सञ्चालनं न करोति, अवरोधं न करोति, अस्याः प्रकृतेः द्वन्द्वात् बहिष्कुर्वन् स्वयं नाग्रे चालयति, तावत् वास्तविक यथार्थ भजनस्य आरम्भः एव न सम्पद्यते। एवं तु भगवान् सर्वतः वक्तुम् आरभते, किन्तु प्रारम्भे स भगवान् स्वरूपस्थ महापुरुषद्वारेण ब्रूते। यद्येतादृशं महापुरुषं भवान् न प्राप्नोति तदा स भवन्तं स्पष्टं न वदिष्यति। इष्टः सद्गुरुः अथवा परमात्मनः सारथी भवनम् एकैव तथ्यमस्ति। साधकस्य आत्मनः जागृते सति तस्य निर्देशाः चत्वारः प्रकारकाः मिलन्ति। पूर्वं तु स्थूलः सुरासम्बन्धी जायते अनुभवः। भवान् चिन्तने समुपविष्टोऽस्ति, कदा भवतां मनः लगितुमुत्सुकः, कियत् सीमा यावत् मनः संलग्नं वर्तते, कदा मनः पलायनं वाञ्छति, कदा च पलायितम्, एवं सर्वं प्रतिक्षणम् इष्टोङ्गस्फुरणेन सङ्केतयति। अङ्गानां स्पन्दनं स्थूलसुरासम्बद्धोऽनुभवोऽस्ति। यः पलान्तराल एव द्वित्रेषु स्थानेषु युगपत् समायाति, भवति विकृते च प्रतिक्षणम् आगन्तुं प्रयतिष्यते। अयं सङ्केतः तदैव आयाति यदा भवान् इष्टस्वरूपम् अनन्यभावेन धारयति। अन्यथा साधारणजीवेषु संस्कारस्य सङ्घर्षेण अङ्गस्पन्दनानि निरन्तरं भवन्ति। येषाम् अङ्गस्पन्दनानाम् इष्टैः न भवति कोऽपि सम्पर्कः। द्वितीयः अनुभवः स्वप्नसुरासम्बद्धः। साधारणमनुष्यः स्ववासनासम्बद्धान् स्वप्नान् अवलोकयति, किन्तु यदा भवान् इष्टं ग्रहीष्यति तदा इमे स्वप्नाः निर्देशे परिवर्तिताः भवन्ति। योगी स्वप्नान् न अवलोकयति, भवितव्यतां निरीक्षते। उपर्युक्तौ उभौ अनुभवौ प्रारम्भिकौ स्तः। कस्यचित् तत्त्वस्थितस्य महापुरुषस्य सान्निध्येन मनसि तान् प्रति श्रद्धाधारणमात्रेण तेषां व्यस्ताव्यस्तसेवया अपि भवन्ति जागृताः।
किन्तु उभाभ्याम् अनुभवाभ्याम् अतिरिक्तौ द्वौ अनुभवौ क्रियात्मकौ स्तः। यौ अनुभवौ क्रियात्मकरूपेण कार्यान्वयनेनैव द्रष्टुं शक्यौ। तृतीयः अनुभवः सुषुप्तिः सुरासम्बद्धो भवति। संसारे सर्वे जनास्तु स्वपन्ति एव। मोहनिशायां सर्वे अचेताः सन्ति। रात्रिन्दिवं यत्किञ्चित् कुर्वन्ति तत्सर्वं तु स्वप्नमेवास्ति। अत्र सुषुप्तेः शुद्धः अर्थः अस्ति यदा परमात्मनः चिन्तनस्य एतादृशी तन्त्री संलगेत् यत् सुरतं ध्यानं नितान्तरूपेण स्थिरं भवेत्। शरीरं जागृतं स्यात्, मनश्च सुप्तं भवेत् इति स्थितौ सः इष्टदेवः पुनः स्वकमेकं संकेतं दास्यति। योगस्य अवस्थानुरूपम् एकं रूपकं नाम दृश्यं दर्शनायते यत् समुचितां दिशां प्रकाशयति, भूतभविष्याभ्याम् अवगतं कारयति। पूज्य महाराजाः कथयन्ति स्म यत् चिकित्सकः यथा संज्ञाहीनतायाः औषधं दत्त्वा समुचितोपचारेण चेतनाम् आनयति, इत्थमेव भगवान् संकेतयति। चतुर्थः अन्तिमश्च अनुभवः समसुरासम्बद्धोऽस्ति। यत्र भवान् सुरतं ध्यानं नियोजितवान् तेन परमात्मना भवतः समत्वं जातः। तदनन्तरम् उत्थाने उपवेशने च गच्छति अटति च सर्वत्र अनुभूतिर्भवितुं प्रारभते। अयं योगी त्रिकालज्ञः भवति। अयमनुभवः त्रिकालेभ्यः परमव्यक्तस्थितिवतः महापुरुषस्य आत्मनः जागृतो भूत्वा अज्ञानजनितम् अखिलमन्धकारं ज्ञानदीपेन नष्टं करोति। अतः परम् अर्जुनश्चकार प्रश्नम्। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वामृषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। भगवन् भवान् परब्रह्म परमधाम तथा परमपवित्रोऽस्ति। यतो हि भवन्तं सर्वे ऋषिगणाः सनातनं दिव्यपुरुषं देवानामपि आदिदेवम् अजन्मानं सर्वव्यापिनं च कथयन्ति। परमपुरुषस्य परमधामस्यैव पर्यायवाचिनः दिव्यपुरुषाः अजन्मादिशब्दाः सन्ति। देवर्षिर्नारदः असितः देवलः व्यासः तथा स्वयं भवान् अपि मां तदेव कथयति। अर्थात् पूर्वं भूतकालोद्भवाः महर्षयः कथितवन्तः साम्प्रतं वर्तमानकाले येषां सान्निध्यम् उपलब्धं वर्तते यथा नारदः देवलः असितः व्यासश्चेति नामानि गृहीतानि ये अर्जुनस्य समकालीनाः आसन्। सत्पुरुषाणां संगतिः अर्जुनस्य कृते सुलभासीत्। भवानपि तदेव कथयति। अतः
सर्वमेतद्ऋतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवान दानवाः। हे केशव, मां प्रति यत् किंचित् भवान् कथयति तत् सर्वमहं सत्यं मन्ये। भवतः व्यक्तित्वं न देवाः जानन्ति न दानवाः। स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम भूतभावनभूतेश देवदेव जगत्पते। हे भूतानामुत्पादक, हे भूतानामीश्वर, हे देवदेव, हे जगतः स्वामिन्, हे पुरुषोत्तम, स्वयं भवानेव आत्मानं जानाति अथवा यस्यात्मनि प्रविष्टो भूत्वा जागृतो भूत्वा भवान् वेदयति स एव जानाति, सोऽपि भवद्बोधनम् अभवत्। अतएव वक्तुमर्हस्य शेषेण दिव्यायात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमांस्त्वं व्याप्य तिष्ठसि। भवानेव स्वपूर्वोक्तविभूतीनां सम्पूर्णरूपेण लेशमात्रम् अपि अनवशेषं वक्तुं सक्षमः। याभिः विभूतिभिः भवान् सर्वलोकं व्याप्तं कृत्वा संस्थितोऽस्ति। कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया। श्रीकृष्णः आसीत् एकः योगी। अतएव अर्जुनः अवदत्, हे योगिन्, केन प्रकारेण निरन्तरं भवन्तं चिन्तयन् भवन्तं जानामि। हे भगवन्, कैः कैः भावैः अहं भवतः स्मरणं करवाणि। विस्तरेणात्मनो योगम् विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। हे जनार्दन, स्वयोगशक्तिं योगविभूतिं च पुनः सविस्तरं कथयतु। संक्षेपतः तु अस्य अध्यायस्य आरम्भे कथितवान्, पुनः ब्रवीतु। कुतो हि अमृततत्त्वस्य प्रदायकानि वचनानि इमानि श्रवणेन नाहं तृप्तिं गच्छामि। रामचरित जे सुनत अघाहि रस विशेष जानात् तिन्ह नाही इति रामचरितमानसम्। यावत् प्रवेशः न मिलति तावत् अमृततत्त्वस्य ज्ञानस्य पिपासा प्रबलायते। प्रवेशात् पूर्वमेव प्राप्तिपथ एवेदं विचार्य कश्चित् उपविष्टः अभवत् यत् बहुज्ञानं लब्धं। तदा स न किञ्चित् ज्ञानवान्। सुस्पष्टमस्ति तस्य मार्गं निरुद्धं भविष्यति। एतदर्थं साधकः पूर्तिपर्यन्तम् इष्टस्य निर्देशं कदापि न जहातु, तथा निर्देशम् आचरणे संवेशनीयम्। अर्जुनस्य उक्तजिज्ञासोपरि योगेश्वरः कृष्णः अकथयत्। श्रीभगवानुवाच,
हन्त ते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे। कुरुश्रेष्ठार्जुन, इदानीमहं स्वदिव्यविभूतिः तासु अपि प्रमुखविभूतिः त्वां कथयिष्यामि। कुतो हि मम विभूतीनां विस्तारस्य अन्तः नास्ति। अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यञ्च भूतानामन्त एव च। अर्जुन, अहं सर्वजीवानां हृदये स्थितः सर्वेषाम् आत्मास्मि, तथा सर्वेषां जीवानाम् आदिर्मध्यश्चान्तश्च अस्मि अहम्। अर्थात् जन्म मरणं जीवनमपि अहमेवास्मि। आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशी। अहम् अदितेर्द्वादश पुत्रेषु विष्णुः, ज्योतिषां मध्ये सूर्यः, वायोः अनेकभेदेषु मरीचि नामा वायुः, तथा नक्षत्रेषु चन्द्रः अस्मि। वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना। वेदेषु अहं सामवेदः अर्थात् पूर्णसमत्वदायक गायनम् अस्मि। देवेषु अहं देवानामधिपतिः इन्द्रः अस्मि। इन्द्रियेषु च मनोऽस्मि, कुतो हि मनसो निग्रहादेवाहं ज्ञेयो भवामि। तथा प्राणिषु तेषां चेतनास्मि। रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसाम् वसूनां पावकश्चास्मि मेरुः शिखरिणामहम्। एकादश रुद्रेषु अहमस्मि शङ्करः। शङ्क अधिक अरः स शङ्करः अर्थात् शङ्खभिः उपरामावस्थायाम् अहमेवास्मि। यक्षेषु राक्षसेषु च अहं धनाधीशः कुबेरः अस्मि। अष्टवसूनाम् अहम् अग्निः, शिखरिणां सुमेरुः अर्थात् शुभानाम् अहं मेलनमस्मि। तत्सर्वोपरि शिखरमस्ति, न तु काचित् भूधरी। वस्तुतः इमानि सर्वाणि योगसाधनानां प्रतीकानि सन्ति। यौगिकाः शब्दाः सन्ति मे। पुरोधसाञ्च मुख्यं मां विद्धि पार्थ बृहस्पतिम् सेनानीनामहं स्कन्दः सरसामस्मि सागरः। पुरस्य रक्षाकर्तॄणां पुरोधसां मां बृहस्पतिं जानीहि। यतो दैवीसम्पदः सञ्चारो भवति। अपरञ्च हे पार्थ, सेनापतिषु अहं स्वामी कार्तिकेयोऽस्मि। कर्मणः त्याग एव कार्तिकः अस्ति, येन चराचरस्य संहारः
प्रलयः इष्टस्य च प्राप्तिर्भवति। जलाशयेषु अहं समुद्रोऽस्मि। महर्षीणां भृगुरहं गिरामस्म्येकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः। महर्षिषु अहं भृगुरस्मि, वाणीषु चैकमक्षरम् ओङ्कारः अस्मि। यस्तस्य ब्रह्मणः परिचायकः अस्ति। सर्वविधयज्ञेषु अहं जपयज्ञोऽस्मि। यज्ञः परमतत्त्वे प्रवेशप्रदायाः आराधनायाः विधिविशेषस्य चित्रणमस्ति। तस्य सारांशः अस्ति स्वरूपस्य स्मरणं, नाम्नः जपश्च। वाणीद्वयात् पारङ्गते सति यदा नाम यज्ञस्य श्रेण्याम् आयाति तदा वाणीतः न जप्यते। स जपः न चिन्तनेन न कण्ठेन प्रत्युत श्वासे जागृतो भवति। केवलं सुरतं श्वाससन्निधौ संयोज्य मनसा निरन्तरं प्रस्थानं करणीयं भवति। यज्ञस्य श्रेणी संवलितस्य नाम्नः आरोहावरोहः श्वासोपरि निर्भरः भवति। अयं जपः क्रियात्मकः। स्थिरवतां हिमालयोऽस्मि, शीतलः समः अचलश्चैकमात्रं परमात्मास्ति। यदा प्रलयो बभूव तदा मनुः तस्मिन् एव शिखरे निबद्धः बभूव। अचलस्य समस्य शान्तस्य च ब्रह्मणः प्रलयो न भवति। तस्य ब्रह्मणः प्राप्तिमाध्यमः अहमस्मि। अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः। सर्वेषु वृक्षेषु अहम् अश्वत्थः अस्मि। अश्वः श्वः यावत् यस्य स्थितेः नास्ति दायित्वम् अस्यापि एवम् ऊर्ध्वमूलमधःशाखम् अश्वत्थः नाम उपरि परमात्मा यस्य मूलमस्ति, अधः प्रकृतिर्यस्य शाखा स्वरूपास्ति। एतादृशः संसार एव एकः वृक्षः अस्ति। यदर्थं पिप्पलस्य संज्ञा मिलिता। सामान्य पिप्पलस्य वृक्षो नहि यत् तस्य पूजां कर्तुम् आरेभे। अत उपरि कथयति कृष्णः यत् सोऽहमस्मि, देवर्षिषु च नारदोऽस्मि। नादस्य रन्ध्रः स नारदः। दैवी सम्पद् इयत् सूक्ष्मा जाता यत् स्वरे उत्पत्स्यमानः ध्वनिः नाम नादः वशमागच्छेत्। ईदृशी जागृतिः अहमस्मि। गन्धर्वेषु अहं चित्ररथः अस्मि। अर्थात् गायनकर्तृषु प्रवृत्तिषु यदा स्वरूपं चित्रितं भवितुं प्रभवेत् स अवस्था विशेषः अहमस्मि। सिद्धेषु अहं कपिलमुनिः अस्मि। काया एवं कपिलः अस्ति। अस्मिन् यदा लगेत् लवः तस्य ईश्वरीय संचारस्य अवस्था अहमस्मि। उच्चैः श्रवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम्। घोटकेषु अमृतादुत्पन्नः
उच्चैश्रवा नामको घोटकः अस्मि। संसारे सकलं वस्तु नश्वरमस्ति। आत्मैव अजरः अमरः अमृतस्वरूपः वर्तते। अनेन अमृतस्वरूपेण यस्य संचारः अस्ति सः अश्वः अहमस्मि। घोटकः गतेः प्रतीकोऽस्ति। आत्मतत्त्वस्य ग्रहणविधौ मनः यदा तत्र गतिं गृह्णाति स एव घोटकः अस्ति। एवं गतिः अहमस्मि। गजेषु ऐरावतनामा गजः अहमस्मि। मनुष्येषु मां राजानं विद्धि। वस्तुतः महापुरुषः एव राजा अस्ति, यस्य सविधे नास्ति अभावः। आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः। शस्त्रेषु अहं वज्रः, गोषु कामधेनुः। कामधेनुस्तु नैतादृशी काचित् गौः या दुग्धस्थाने स्वामिष्टव्यञ्जनं परिवेशयति। ऋषिवसिष्ठस्य आश्रमे कामधेनुः आसीत्। वस्तुतः गोपदम् इन्द्रियाणां बोधकमस्ति। इन्द्रियाणां संयतिभवनम् इष्टं वशे कर्तॄणां महापुरुषाणां मध्ये मिलति। येषाम् इन्द्रियाणि ईश्वरानुरूपाणि भवन्ति स्थिराणि, तदर्थं तस्येन्द्रियाणि कामधेनवः भवन्ति। पुनस्तु जो इच्छा करिहऊं मन माहि, हरिप्रसाद कछु दुर्लभ नाही इति रामचरितमानसम्। तदर्थं किमपि वस्तु न भवति दुर्लभम्। प्रजननकर्तृषु नवीनस्थितेः प्रकटयिता अहमस्मि। प्रजननम् एकस्मिन् पक्षे बालकः गर्भात् बहिरुत्पन्नः क्रियते। चराचरे विविधजीवाः नानायोनितः मूषकाः पिपीलिकाः दिवानिशं जायन्ते। नेत्थं प्रत्युदेकस्याः स्थितेः अपरा स्थितिः प्रादुर्भाव्यते। अनेन प्रकारेण वृत्तीनां परिवर्तनं भवति। तत्परिवर्तितस्वरूपम् अहमस्मि। सर्पेषु अहं वासुकिः अस्मि। अनन्तश्चास्मि नागानां वरुणो यादसामहम् पितॄणामर्यमा चास्मि यमः संयमतामहम्। नागेषु अहम् अनन्तः अर्थात् शेषनागोऽस्मि। यथार्थतः नायं कश्चित् सर्पः। गीतायाः समकालीनपुस्तके श्रीमद्भागवत महापुराणे अस्य शेषनागस्य रूपचर्चा वर्तते, यत् अस्याः भूमेस्त्रिंशत् सहस्रयोजनदूरं परमात्मनः वैष्णवीशक्तिः वर्तते। यस्य शिरसि इयं पृथ्वी सर्षपबीजवत् भाररहिता स्थिता वर्तते। तस्मिन् युगे योजनस्य किमासीत् मानदण्डः? पुनरपि एतावती दूरी अत्याधिका अस्ति। वस्तुतः इदम् आकर्षणशक्तेः चित्रणम् अस्ति। वैज्ञानिकाः यस्य वस्तुनः ईथर इति संज्ञां दत्तवन्तः, तस्य ईथर प्रभावतः ग्रहाः उपग्रहाः सर्वे वैज्ञानिकदृष्ट्या स्थिराः सन्ति। तस्मिन् शून्ये
ग्रहाणां कोऽपि भारः न वर्तते। सा शक्तिः सर्पकुण्डलीवत् सर्वान् ग्रहान् वेष्टितवती। एष एव सः अनन्तः येन पृथिवी धार्यते। श्रीकृष्णः कथयति एवं, भूतेश्वरीयशक्तिः अहमस्मि। जलचरेषु तेषाम् अधिपतिः अहं वरुणः अस्मि। तथा पूर्वजेषु अहम् आर्यमा अस्मि। अहिंसा सत्यमस्तेय ब्रह्मचर्यमपरिग्रहाः एते पञ्चयमाः सन्ति। एतेषां पालने समागन्तुकानां विकाराणां कर्तनम् अर्हः अस्ति। विकाराणां शमनेन पितरः अर्थात् भूतसंस्काराः तृप्यन्ति, निवृत्तिं प्रदत्ते। शासनकर्तृषु अहं यमराजः अस्मि, अर्थात् उपर्युक्त अहिंसादि पञ्चयमानां नियामकः अस्मि। प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहम्। मृगाणां च मृगेन्द्रोऽहम् वैनतेयश्च पक्षिणाम्। दैत्येषु अहं प्रह्लादोऽस्मि। पर अधिक आह्लादः नाम परस्य कृते आह्लादः। वस्तुतस्तु प्रकर्षेणाह्लादयतीति प्रह्लादः इति व्युत्पत्तिः समीचीना। आसुरी सम्पदि विद्यमानायाम् ईश्वरस्य आकर्षणस्वरूपा विकलता प्रारभते, येन परमप्रभोः दिग्दर्शनं भवति। एवं प्रेमोल्लासः अहमस्मि। गणकानाम् अहं समयोऽस्मि। एकः द्वौ त्रयश्चत्वारः इत्यादि संख्या, क्षणः, घटी, दिनं, पक्षः, मासादि नहीं, प्रत्युत ईश्वरस्य चिन्तने व्यतीतो हि समयः अहमस्मि। अत्र तु यद् जागत में सुमिरन करे सोवत में लवलाय, अनवरत चिन्तने समयः अहमस्मि। पशुषु मृगराजः, योगी अपि मृ अधिक ग अर्थात् योगरूपे जंगले गमनकर्ता अस्ति। तथा पक्षिषु गरुडः अस्मि। ज्ञानमेव गरुडः अस्ति। यत् ईश्वरीयानुभूतिः आगन्तुम् आरभते तदेदं मनः स्वाराध्यस्य वाहनं घटते। यदायं मनश्च संशययुक्तं भवति तदा सर्पायते, दशति, योनिषु प्रक्षिपति। गरुडः वाहनमस्ति विष्णोः। या सत्ता विश्वस्मिन्नणुरूपेण सञ्चारिता वर्तते, ज्ञानसंयुक्तं मनः तां सत्तां स्वस्मिन् धारयति, तस्य वाहकः भवति। श्रीकृष्णः ब्रवीति, इष्टस्य धारकं मनः अहमस्मि। पवनः पवतामस्मि, रामः शस्त्रभृतामहम्। झषाणां मकरश्चास्मि, स्रोतसामस्मि जाह्नवी। पवित्र कर्तृषु अहं वायुः अस्मि। शस्त्रधारिषु अहं रामः अस्मि। रमन्ते योगिनः यस्मिन् स रामः। योगिनः कस्मिन् रमन्ते? अनुभवे। ईश्वरः इष्टरूपेण यन्निर्देशनं दत्ते योगिनः तस्मिन्नेव रमन्ते। तस्याः जागृतेः नाम रामः अस्ति। सा जागृतिः अहमस्मि।
मत्स्येषु अहं मकरः अस्मि, नदीषु च अहं गंगा अस्मि। सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन, अध्यात्मविद्या विद्यानां वादः प्रवदतामहम्। हे अर्जुन, सृष्टेः आदिरन्तो मध्यश्च अहमस्मि। विद्यासु अहमध्यात्मविद्यास्मि। या आत्मनि आधिपत्यं दापयेत् सा विद्या अहमस्मि। संसारे प्रायः प्राणिनः मायायाः आधिपत्ये वर्तन्ते। रागद्वेषाभ्यां कालेन कर्मणा स्वभावेन गुणैश्च प्रेरिताः सन्ति जनाः। एतेषाम् आधिपत्यात् निस्सार्य आत्माधिपत्ये नयन्ती नायिका विद्या अहमस्मि, या अध्यात्मविद्या कथ्यते। परस्परं संभावितेषु विवादेषु ब्रह्मचर्चा विषये या निर्णायिका वार्ता सा अहमस्मि। शेषे निर्णयाः तु अनिर्णिताः भवन्ति। अक्षराणामकारोऽस्मि, द्वन्द्वः सामासिकस्य च, अहमेवाक्षयः कालो, धाताहं विश्वतो मुखः। अहम् अक्षरेषु अकारः ओङ्कारस्तथा समासेषु द्वन्द्वनामकः समासोऽस्मि। अक्षयकालः अहमस्मि। कालः सदैव परिवर्तनशीलः अस्ति, किन्तु ससमयः यः अक्षये अजरे अमरे परमात्मनि प्रवेशं दापयति सा अवस्था अहमस्मि। विराट् स्वरूपः अर्थात् सर्वत्र व्याप्तः सर्वस्य धारणपोषणयोः कर्ता अहमस्मि। मृत्युः सर्वहरश्चाहम्, उद्भवश्च भविष्यताम्, कीर्तिः श्रीर्वाक्च नारीणाम्, स्मृतिर्मेधा धृतिः क्षमा। अहं सर्वेषां नाशकारकः अर्थात् मृत्युः तथा अग्रे संभवानाम् उत्पत्तेः कारणम् अहमस्मि। स्त्रीषु अहं यशः कीर्तिः शक्तिः वाक्पटुता स्मृतिः मेधा बुद्धिः धैर्यं क्षमा च अहमेवास्मि। योगेश्वर श्रीकृष्णानुसारेण द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च इति 15 षोडशतमश्लोके पुरुषाः द्विप्रकारकाः भवन्ति, क्षराः अक्षराश्च। सर्वेषां भूतानाम् उत्पत्तेः विनाशस्य च प्रयोजकशरीराः क्षराः पुरुषाः सन्ति। ते पुरुषाः नार्यः किमपि कथिताः सन्तु, किन्तु कृष्णस्य शब्देषु ते सर्वे पुरुषाः एव सन्ति। द्वितीयोऽस्ति अक्षरपुरुषः, यः कूटस्थः चित्तस्य स्थिरकाले दृष्टिपथायते। इदमेव कारणमस्ति यदस्मिन् योगपथे स्त्रीपुरुषाः सर्वे समानस्थितिवन्तः महापुरुषाः प्रादुर्बभूवुः। अत्रापि बुद्ध्यादयः नारीणां गुणाः कथिताः। किम् एतेषां सद्गुणानाम् आवश्यकता पुरुषाणां कृते न भवति? क एतादृशः पुरुषः वर्तते यः श्रीमान्
कीर्तिमान् वक्ता स्मरणशक्तिसम्पन्नः मेधावी धैर्यवान् क्षमावान् च भवितुं नार्हति। बौद्धिकस्तरेण दुर्बलेषु बालकेषु एतेषां गुणानां विकासाय पितरौ पठनस्यातिरिक्तां व्यवस्थां कुर्वन्ति। अस्मिन् श्लोके कथ्यते यदिदं लक्षणं नारीषु व्याप्तं वर्णितम्। अतः भवन्तः विचारं कृत्वा पश्यन्तु कास्ति स्त्री। वस्तुतः भवतः हृदयस्य प्रवृत्तिरेवास्ति नारी। एतासु पूर्वोक्तगुणानां सञ्चारः आवश्यकः। एतेषां गुणानां धारणकरणं स्त्रीलिङ्गस्य पुल्लिङ्गस्य च सर्वस्य कृते परमोपयोगी यन्मया सम्भवः। बृहत्साम तथा साम्ना गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहम् ऋतूनां कुसुमाकरः। गायनं कर्तुं योग्यश्रुतिषु अहं बृहत्साम अर्थात् बृहतां संयुक्तः समत्वदायकं गायनमस्मि। अर्थात् एतादृशी जागृतिः अहमस्मि। छन्देषु अहं गायत्री छन्दः अस्मि। गायत्री कश्चित् मन्त्रः नास्ति यस्य पठनेन मुक्तिर्मिलति। प्रत्युत एकं समर्पणात्मकं छन्दः अस्ति। वारत्रयमिष्टात् विचलिते सति तदनु ऋषिः विश्वामित्रः आत्मानम् इष्टं प्रति समर्पयन् अवोचत् ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अर्थात् भूः भुवः स्वश्च त्रिषु लोकेषु तत्त्वरूपेण व्याप्तदेव भवानेव वरेण्यः अस्ति। मह्यम् एतादृशीं बुद्धिं ददातु, एतादृशीं प्रेरणां करोतु यदहं लक्ष्यं प्राप्तं कर्तुं शक्नुयाम्। इयं मात्रमेका प्रार्थनास्ति। साधकः स्वबुद्धिबलेन यथार्थनिर्णयं ग्रहीतुं न प्रभवति यत् कदाहं सत्यं कदा अहञ्च अलीकम्। तस्य समर्पिता प्रार्थना अहमेवास्मि। यत्र कल्याणः सुनिश्चितः यतो हि स ममाश्रितो जातो बभूव। मासेषु शीर्षस्थः मार्गः अहमस्मि यस्मिन् सर्वदैव आह्लादो नाम हिंदी भाषायां बहारः भवेत्। एतादृशः ऋतुः हृदयस्य एतादृशी अवस्था अहमप्यस्मि। द्यूतं छलयतामस्मि तेजस्तेजस्विनामहम् जयोऽस्मि व्यवसायोऽस्मि सत्वं सत्त्ववतामहम्। तेजस्वी पुरुषाणाम् अहं तेजोऽस्मि। द्यूते छलकर्तॄणाम् अहं छलमस्मि। तदात्वभवदच्छं द्यूतं खेलनीयम्। तस्मिन् द्यूते छलछद्माचरणं करणीयम्। तत्रैव भगवन्निवासः। नहि नहि नैतत् किञ्चिदपि। इयं प्रकृतिः एकं द्यूतमस्ति। लुण्ठिकेयम्। अस्याः प्रकृतेः द्वन्द्वात् निस्सरितुं गोपनीयरूपेण भजनं छलमुच्यते। छलन्तु नात्र वर्तते, किन्तु रक्षार्थं छलमपि आवश्यकं भवति। जडभरतवत्, उन्मत्तवत्, नेत्रान्धवत्, बधिरवत्, मूकवच्च
हृदयतः बहुज्ञः भवन् सन्नपि इत्थं स्थितिं निर्मापयेत् यथा अनभिज्ञः शृण्वन् अपि अश्रोता पश्यन्नपि नेत्रान्धः इति स्थितिं परिपालयन् गोपनीयरूपेणैव भजनस्य विधानम् अस्ति। तदैव साधकः प्रकृतिपुरुषयोः द्यूते पारं प्राप्नोति। एवं विजयीनां विजयः अहमस्मि। व्यवसायिनां च निश्चयः यः द्वितीयाध्याये 41तमे श्लोके वर्णितः सः अपि च अस्मिन् योगे निश्चयात्मिका क्रियैका अस्ति। बुद्धिः अपि एका, दिशा एकैवास्ति। अतः क्रियात्मकबुद्धिः अहमेवास्मि। सात्विकपुरुषाणां तेजः ओजश्च अहमेवास्मि। वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः। वृष्णिवंशे अहं वासुदेवः अर्थात् सर्वत्र वासकर्ता देवः अस्मि। पाण्डवेषु अहं धनञ्जयः, पुण्यमेव पाण्डुः अस्ति। आत्मिकसम्पत्तिश्च स्थिरा सम्पत्तिः अस्ति। पुण्येन प्रेरितो भूत्वा आत्मिकसम्पत्तेः अर्जयिता धनञ्जयः अहमस्मि। मुनिषु अहं व्यासः, परमतत्त्वम् अभिव्यक्तं यस्मिन् विद्यते क्षमता स मुनिः अहमस्मि। कविषु उशना अर्थात् तस्मिन् प्रवेशदायकः काव्यकारः अहमस्मि। दण्डोदमयतामस्मि नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम्। दमनकर्तृषु अहं दमनशक्तिः अस्मि। विजिगीषूणाम् अहं नीतिः अस्मि। गोपनीयभावेषु अहं मौनमस्मि। ज्ञानवतां साक्षात्कारेण प्राप्तव्यपूर्णज्ञानं च अहमस्मि। यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् स्यान् मया भूतं चराचरम्। अर्जुन, सर्वभूतानाम् उत्पत्तेः अहमेव कारणम्। यतो हि चराचराः न केऽपि सन्ति जीवाः ये मद्रहिताः स्युः। अहं सर्वत्र व्याप्तोऽस्मि, सर्वं मम सन्निधौ वर्तते। नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तूद्देशतः प्रोक्तो विभूतेर्विस्तरो मया। परन्तप अर्जुन, मम दिव्य विभूतीनां नास्ति अन्तः। स्वविभूतीनां विस्तारस्तु अहं संक्षेपतः अकथयम्। वस्तुतः ताः सन्ति अनन्ताः। अस्मिन् अध्याये कासाञ्चित् विभूतीनां चित्रणं चित्रितं, यतो हि अग्रिमाध्याये धनञ्जयः इमाः सर्वाः दिदृक्षते। कुतो हि प्रत्यक्षदर्शनेनैव विभूतयः ज्ञातुं शक्नुवन्ति। विचारधारां बोद्धुं
संक्षेपतः अर्थः प्रदत्तः। यद्यद्विभूतिमत्सत्त्वम् श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वम् मम तेजोंशसम्भवम्। यानि यानि अपि ऐश्वर्ययुक्तानि कान्तियुक्तानि शक्तियुक्तानि च वस्तूनि सन्ति तानि तानि त्वं मम तेजसः एकांशमात्रेणोत्पन्नानि बुध्यस्व। अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत्। अथवा अर्जुन इत्युक्त बहुविभूति ज्ञानेन किं ते प्रयोजनम्? अहम् इदमखिलं जगत् एकांशमात्रेण धारयित्वा स्थितोऽस्मि। उपर्युक्त विभूतीनां वर्णनस्य नैतत् तात्पर्यं यत् मानवः अर्जुनः वा सर्वाणि वस्तूनि अर्चितुं लगन्तु। प्रत्युत श्रीकृष्णस्य आशयः केवलम् इयान् अस्ति यत् सर्वतः श्रद्धां समाकृष्य केवलं तस्मिन् अविनाशिनि परमात्मनि संयोजयेयुः। एतेनैव तेषां कर्तव्यं पूरयति। निष्कर्षः: अस्मिन् अध्याये श्रीकृष्णेन उक्तम् अर्जुन अहं त्वाम् उपदेक्ष्यामि यतोहि त्वं मम अतिशयप्रियः। पूर्वमुक्तं पुनः वक्तुं यते कुतो हि पूर्तिपर्यन्तं सद्गुरुतः श्रवणस्य भवति आवश्यकता। ममोत्पत्तिं न देवाः न च महर्षयः जानन्ति। कुतो हि तेषाम् अपि अहम् अस्मि आदिकारणम्। यतो हि अव्यक्तस्थितेः पश्चात् सार्वभौमस्य अवस्थां स एव जानाति यत् अतीतम्। यः माम् अजन्मानम् अनादिम् सर्वलोकस्य महेश्वरम् साक्षात्कारसहितम् अवगच्छति स एव ज्ञानी। बुद्धिः ज्ञानम् असम्मूढता इन्द्रियाणां दमनम् मनसः शमनम् सन्तोषः तपः दानं कीर्तिः च इमे भावाः अर्थात् दैवी सम्पदः इमानि लक्षणानि मत्तः दत्तानि सन्ति। सप्तमहर्षिजनाः अर्थात् योगस्य सप्तभूमिकाः ततोपि प्राग्भवाः तदनुरूपाः अन्तःकरणस्य चत्वारः भेदाः तदनुकूलं मनश्च यत् स्वयंभूः अस्ति स्वयं रचयिता अस्ति। एते सर्वे मयि भावसंस्थापकाः सुरतिकारकाः श्रद्धावन्तश्च सन्ति। संसारे सर्वाः प्रजाः मत्तः एव समुत्पन्नाः सन्ति। अर्थात् साधनशीलाः प्रवृत्तयः मम प्रजाः सन्ति। एतासां प्रवृत्तीनां समुत्पत्तिः स्वतः न हि प्रत्युत गुरोः सकाशात् भवति। यो योगी उपर्युक्ताः मम विभूतिः साक्षात् जानाति स निस्सन्देहं मयि एकीभावेन प्रवेष्टुम् अर्हः। अर्जुन अहमेव सर्वेषाम् उत्पत्तेः कारणम्। इत्थं ये श्रद्धया बुध्यन्ते ते अनन्यभावेन मां चिन्तयन्ति। निरन्तरं मयि मनसा बुद्ध्या प्राणैश्च भवन्ति संलग्नाः। परस्परं मम गुणानां चिन्तनं मयि रमन्ते च। तेषां निरन्तरं मयि संयुक्तेषु पुरुषेषु अहं
योगे प्रवेशं कारयित्रीं बुद्धिं प्रददामि। एतदपि ममैव अनुदानम् अस्ति। केन प्रकारेण बुद्धिः योगोदीयते? तदा अर्जुन आत्मभावस्थ नाम तेषाम् आत्मसु जागृतो भूत्वा अहम् उपस्थितः भवामि, तथा तेषां हृदये अज्ञानजनितमन्धकारं ज्ञानरूपदीपकेन नाशयामि। अर्जुनः अपृच्छत्, भगवन्, भवान् परमपवित्रः, सनातनः, दिव्यः, अनादिः, सर्वत्र व्याप्तः च अस्ति। इत्थं महर्षिगणाः कथयन्ति। तथा वर्तमाने देवर्षिर्नारदः, देवलः, असितः, व्यासः, भवान् चापि तदेव कथयति। इदं सत्यमपि अस्ति यत् भवन्तं न देवाः जानन्ति न च दानवाः। स्वयं भवान् यं ज्ञापयतु स एव जानाति। भवानेव स्वविभूतीनां वर्णने समर्थः। अतः जनार्दन, भवान् स्वविभूतीनां सविस्तरं वर्णनं करोतु। पूर्तिपर्यन्तम् इष्टात् श्रवणस्य प्रबलोत्कण्ठा परमावश्यकी। अग्रे इष्टस्य अन्तराले किमस्ति तत् साधकः कथं जानीयात् इति प्रश्नोपरि उत्तररूपेण योगेश्वरेण श्रीकृष्णेन पृथक् पृथक् स्वकीया 81 संख्याकाः विभूतयः समासतः वर्णिताः, यासु काश्चन योगसाधने प्रवेशविधानेन सह प्राप्तव्यानाम् अन्तरङ्गविभूतीनां चित्रणमस्ति। समाजे ऋद्धिसिद्धिभ्यां साकं प्राप्तव्यासु विभूतिषु प्रकाशं प्रससार। अन्ते च सबलम् अकथयत्, अर्जुन, बहुज्ञानेन किमस्ति ते प्रयोजनम्? अस्मिन् संसारे यानि कानिचित् तेजोमयानि ऐश्वर्ययुक्तानि वस्तूनि विद्यन्ते तानि सर्वाणि मम तेजसः अंशमात्रे संस्थितानि सन्ति। वस्तुतः मम विभूतयः अनन्ताः सन्ति। एवं कथयन् योगेश्वरः श्रीकृष्णः अस्य अध्यायस्य पटाक्षेपं चकार। अस्मिन् अध्याये श्रीकृष्णेन स्वविभूतीनां मात्र बौद्धिकं ज्ञानं प्रदत्तम्, येन अर्जुनस्य श्रद्धा सर्वतः निवृत्य एकस्मिन् इष्टे संलगेत्। किन्तु अयि बन्धुगणाः, सर्वं श्रुत्वा बुद्ध्वा च अग्रे चलित्वा ज्ञानं शेषमेवावतिष्ठते। अयं क्रियात्मकः पन्थाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतिवर्णनं नाम 10मोऽध्यायः। इति श्रीमत्परमहंसपरमानन्दस्य शिष्येण स्वामिना अडगडानन्दकृते श्रीमद्भगवद्गीतायाः यथार्थगीताभाष्ये विभूतिवर्णनं नाम 10मोऽध्यायः। हरिः ॐ तत्सत्।